तदस्मादादिकं कर्मणिकलं ज्ञानशोत्रिणाम् अस्मै समस्तवेदातविदेविगणसे नमः सुरस्वतीगणे पूर्णं शास्त्रकल्लोलसङ्गलाम् वेट्टवाचकं शुद्धं वन्दे श्रीविगणात्मकाम् श्रीलक्ष्मीवल्लभारम्भां विगणामुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् अस्मद्गुरुभ्यो नमः अस्मद्गुरुभ्यो नमः श्रीमद्विगणसमागुरवे नमः नमसो तदभ्यां यत्तं देवं यत्तदेवन्नास्ताम् अनवरादानविदानप्रयन्ता सदङ्गे वैरदरस्वैरा इदं ब्रह्मपुरमे ब्रह्मापुराजस्वरं शुक्लां वरदं विष्णुं हरिवर्णं चतुर्भुजां प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये यस्य धर्मग्राह्या वारिषद्या परश्वरा यज्ञं विघ्नं सर्वं विकर्षणं तमाश्रये श्री गोविन्द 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 अद्य श्री भगवतो महापुरुषस्य महाविष्णुवाक्याय प्रवर्तमानस्य आद्यब्रह्मणा द्वितीयपरार्थे श्रीशैलवाकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमे पादे शम्भुद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे गोदावर्यां दक्षिणे तीरे कौण्डिन्यमण्डले आग्नेये कोणे काञ्चीप्रदेशे अस्मिन् वर्धमाने प्रवारीक प्रभवादि षट्संवत्सराणां मध्ये श्रीविमुखी नाम संवत्सरे उत्तरायणे शशिऋतौ मीनमासे कृष्णपक्षे एकादश्यायां शुभतिथौ वासराः भृगुमासयुक्तायां श्रवणनक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकर्ण एवं गुण विशेषेण वसिष्ठायाम् अस्यां सुपतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीभूमिलीलासमेतस्य श्रीभगवान्तकोटिब्रह्माण्डनायकस्य एतत् छिन्नगुणविनायकाः श्रीसुतस्वामिनः सुतस्नेभ्यः लोकक्षेमार्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं इष्टकाम्य सिद्ध्यर्थं लोकक्षेमार्थं सुतस्नेभ्यकर्माङ्गम् आचर्वन् त्वां वृणीमः